तुते विश्वरत्समरुष्टयम् भवभजत्सङ्गरे क्षीरेण स्नापयामि ओमाप्यायस्वतमे तुते विश्वरत्समरुष्टयम् भवभजत्सङ्गरे क्षीरेण स्नापयामि ॐ वज्रनखाय विद्महे तेष्टरग्गष्ट्राय धीमहि तन्नो नारदिगम्ह प्रचोदयात् महादेव्यै च विद्महे नृसिंहपत्नी च धीमहि तन्नो अमृतवल्ली अमृतवल्ली समेतस्य लक्ष्मीनारसिंहस्वामिने नमः क्षीरस्नानं समर्पयामि दधिक्रावण्योकारुषं जष्णोरक्ष्वस्य वाजिनः सुरभिनो मुखाकरतु प्रणायोगं जटारिषदो दधिस्नानं समर्पयामि ॐ दधिक्रा जिष्णारस्वस्य वाजिनः सुरभिनो मुखाकरतु आयोगुं चिदारिषदो दद्नास्नपयामि दधिक्रावण्योकारजं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरतु चिदारिषदो दद्नास्नपयामि दधिस्नानानन्तरं शुद्धोदकस्नानम् ॐ वज्रनकाय विद्महे तेष्टरग्गष्ट्राय धीमहि तन्नो नारदिगं न प्रचोदयात् दधिस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि शुक्रमसेरि आज्याम् शुक्रमसिज्योतिर्दधिस्नानानन्तरं नीराजनं विश्वरचक्रवद विश्वनामका विश्वरात्मवद विश्वरत्मा संदाहुद्यान्नमसंवत्सरेद्यावापदवेदनयं देवैकः आज्यस्नानं न शुक्रमसिज्योतिर्ददेजोतिदेवो वत्स विदात्मनात्मच्छिद्रेण वसो सूर्यस्य रश्मवेः आज्येन स्नापयामि आज्यस्नानानन्तरं शुद्धोदकस्नानम् तत्पुरुषाय विद्महे ॐ वज्रनकाय विद्महे तेष्टरग्गष्ट्राय धीमहि तन्नो नारदिगं प्रचोदयात् आज्यस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि रङ्गनीराजनं न विश्वरचक्रवद विश्वरा विश्वरात्मान संदाहुभ्यान्नमत्रैर्द्यावा प्रतिवेदनयं देवैकः आज्यस्नानानन्तरं मौसरनीराजनं दर्शयामि मधुवादाय मधुवादारदाय मधुक्षरं दिन्दवः माध्वेर्न सन्दोजरेः मदनक्तमुदोजति मनुमत्पार्थिवकुम्रजः मरज्योरस्तु नः पिता मधुमान्नावनस्पतिर्मधुमागं नस्तु सूर्यः माध्वेर्गावो भवन्तु नः मधुना स्नपयामि अवाय लक्ष्मीनारसिंहस्वामिने नमः मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि औसरनीराजनं न इष्टं च उभयजनोद्यावा पृथिवे अगं न तस्वाद इह कटिर्वामस्वेदं च नमो देवेभ्यः औसरनीराजनं दर्शयामि स्वारफोस्तु दिव्याय शर्कराम् स्वारमित्राय वरुणाय वाजवे बृहस्पतये मधुमाकम्बराभ्यः शर्करया स्नपयामि स्वारपवत्सदिव्याय जन्मने स्वाररिन्द्राय वेदनाम्ने स्वादरमित्राय वरुणाय वाजवे बृहस्पतये मधुमाकम्बराभ्यः शर्करया स्नपयामि याः फलनीर्या इति फलोदकं शर्करस्नानानन्तरम् औसरनीराजनम् उत्परमम्बरकं दुरापञ्चन्दोरयाः जने मजक्षराननं दद्विप्राजोन्यवोजाग्रवागं दपश्चमिन्दुते विष्णोर्यत्परमम्बरम् औदरनीराजनन्दरजयामि नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः
ఫలోదకస్నానం నాపలా పుష్పాయాచ్చ పుష్పణే రస్ఫలప్రదోరాస్తానో మంచన్పకం నతః ఫలోదకస్నానం సమర్పయామి ఫలపంచామృతస్నానానంతరం హరిద్రోదకస్నానం దేహనః ఉషతేరివ మాతరః రస్మారంగమామపో క్షయాయ జిన్వతాపో జనయదా జనః ఫలపంచామృతస్నానానందం ఆవాయ అమృతవల్లేతమేరస్య లక్ష్మీ నృసింహస్వామినే నమః శుద్ధోదకస్నానం సమర్పయామి హరిద్రోదకస్నానం మనపకామనే యస్యామిరణ్యం విందయంగామశ్వం పురుషానహం అశ్వపూర్వాన్ రథమధ్యానస్తినారబ్ధబోధినే శ్రియం దేవేముపహ్వయే శ్రీర్మా దేవే జరదాం తాం సోస్మిరామిరణ్య ప్రాకారామార్ద్రాం జ్వలంతే సుప్తాం తర్పయంతే పద్మే సదాం పద్మవర్ణాం దామ్యోపహ్వయే శ్రియం చంద్రాం ప్రభాసాం యజదాజ్వలంతేం శ్రియం లోకే రేవదిష్టామదారా तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्नेनश्वरान् वामृणे आदित्यवर्णेन वदो जातो वनस्पतिस्तवरक्षोरबिल्वः तस्य फलानि तपसानन्दमायां ददायाश्च बाह्याः लक्ष्मीः उपैरुमां देवसखः कीर्तिश्च मणिनाथः प्रारर्भोरोऽस्मिराश्रयेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षिप्यपादामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभोजमसमृद्धिं च सर्वानिर्णतमे ग्रहात् गन्धद्वारां दुरादर्शान् नित्यपुष्पाङ्गरेषणे ईश्वरेकं दर्पभूराणां दाम्योपह्वये श्रियम् वाजसत्यमजेमहे पशूनां रोममन्यस्य मयि श्रेयश्रयनायजः कर्धमेन प्रजा भूरा मयिदं तपकर्धमा श्रियं वादय मे कुले मातरं पद्ममालिने आपस्सृजं दस्तिग्रावे चक्रे रवसमे गृहे निजदेवे मातरं श्रियं वादय मे कुले आर्धां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यः करिणीं यष्टिं सुवर्णां देवमालिनीं सूर्यां हिरण्मयीं लक्ष्मी